सूर्यस्पर्धि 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 किरीटं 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 सूर्यस्पर्धिकिरीटं सूर्यस्पर्धिकिरीटं सूर्यस्पर्धिकिरीटम्। ऊर्ध्वतिलक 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 प्रोद्भासि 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 फालान्तरं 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 सूर्यस्पर्धिकिरीटं सूर्यस्पर्धिकिरीटं सूर्यस्पर्धिकिरीटम्। ऊर्ध्वतिलकप्रोद्भासि फालान्तरम् ऊर्ध्वतिलकप्रोद्भासि फालान्तरम् ऊर्ध्वतिलकप्रोद्भासि फालान्तरम्। सूर्यस्पर्धिकिरीटम् ऊर्ध्वतिलकप्रोद्भासि फालान्तरम् सूर्यस्पर्धिकिरीटम् ऊर्ध्वतिलकप्रोद्भासि फालान्तरम् सूर्यस्पर्धिकिरीटम् ऊर्ध्वतिलकप्रोद्भासि फालान्तरम्। कारुण्य आकुलनेत्रं कारुण्याकुलनेत्रं कारुण्य आकुलनेत्रम्। आर्द्रहसित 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 उल्लासं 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 सुनासापुटं सुनासापुटं सुनासापुटं। कारुण्य आकुलनेत्रं कारुण्याकुलनेत्रं कारुण्याकुलनेत्रम्। आर्द्रहसित उल्लासम् आर्द्रहसित उल्लासम् आर्द्रहसित उल्लासं सुनासापुटं सुनासापुटं सुनासापुटं। कारुण्याकुलनेत्रं कारुण्याकुलनेत्रं कारुण्याकुलनेत्रम्। आर्द्रहसित उल्लासं सुनासापुटम् आर्द्रहसित उल्लासं सुनासापुटम् आर्द्रहसित उल्लासं सुनासापुटम्। कारुण्याकुलनेत्रम् आर्द्रहसितोल्लासं सुनासापुटम् कारुण्याकुलनेत्रम् आर्द्रहसितोल्लासं सुनासापुटम् कारुण्याकुलनेत्रम् आर्द्रहसितोल्लासं सुनासापुटम्। गण्डोध्यन् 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 मकराभकुण्डलयुगं मकर आभकुण्डलयुगं मकराभकुण्डलयुगं। गण्डोध्यन् मकराभकुण्डलयुगं गण्डोध्यन् मकराभकुण्डलयुगं गण्डोद्यन् मकराभकुण्डलयुगं। कण्ठोज्ज्वलत् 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 कौस्तुभं कौस्तुभं कौस्तुभं। गण्डोद्यन् मकराभकुण्डलयुगं गण्डोद्यन् मकराभकुण्डलयुगं गण्डोद्यन् मकराभकुण्डलयुगं। कण्ठोज्ज्वलत् कौस्तुभं कण्ठोज्ज्वलत् कौस्तुभं कण्ठोज्ज्वलत् कौस्तुभं। गण्डोध्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत् कौस्तुभं गण्डोध्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत् कौस्तुभं गण्डोध्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत् कौस्तुभं। गण्डोध्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत् कौस्तुभं गण्डोध्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत् कौस्तुभं गण्डोध्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत् कौस्तुभं गण्डोध्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत् कौस्तुभं। त्वद्रूपं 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 वनमाल्य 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 हारपटल। हारपटल हारपटल श्रीवत्सदीप्रं भजे श्रीवत्सदीप्रं भजे श्रीवत्सदीप्रं भजे। त्वद्रूपं वनमाल्यहारपटल त्वद्रूपं वनमाल्यहारपटल त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे श्रीवत्सदीप्रं भजे श्रीवत्सदीप्रं भजे। त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे। त्वद्रूपं வனமால்யஹாரபடல ஸ்ரீவத்சதீப்ரம் பஜே. இப்போ ஃபுல்லாக சொல்லலாம். சூரியஸ்பர்தி கிரீட்டம் ஊர்த்வதிலக புரோத்பாசி பாலாந்தரம் சூரியஸ்பர்தி கிரீட்டம் ஊர்த்வதிலக புரோத்பாசி பாலாந்தரம் சூரியஸ்பர்தி கிரீட்டம் ஊர்த்வதிலக प्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमाद्रहसितोल्लासं सुनासापुटं कारुण्याकुलनेत्रम् आद्रहसितोल्लासं सुनासापुटं खण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलात् कौस्तुभम् गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभं गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभं त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे। त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे। सूर्यस्पर्धिकिरीटम् ऊर्ध्वतिलकप्रोद्भासि फालान्तरं कारुण्याकुलनेत्रम् आद्रहसितोल्लासं सुनासापुटं गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभम् त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे। सूर्यस्पर्धिकिरीटम् ऊर्ध्वतिलकप्रोद्भासि फालान्तरं कारुण्याकुलनेत्रम् आद्रहसितोल्लासं सुनासापुटं गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभम् त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे।